श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे सप्तमः सर्गः। विष्णुना माल्यवतः वधः। नारायणगिरिं ते तु गर्जन्तो राक्षसाम्बुदाः ववर्षुः शरवर्षेण वर्षेणेवाद्रिमम्बुदाः। श्यामावदातस्तैर्विष्णुः नीलैः नक्तञ्चरोत्तमैः वृतोऽञ्जनगिरिवासीत् वर्षमाणैः पयोधरैः। शलभा इव केदारं मशका इव पर्वतं यथामृतघटं दंशाः मकरा इव चार्णवम्। तथा रक्षोधनुर्मुक्ताः वज्रानिलमनोजवाः हरिं विशन्ति स्म शराः लोका इव विपर्यये। स्यन्दनैः स्यन्दनगताः गजैश्च गजपृष्ठगाः अश्वारोहास्तथाश्वैश्च पादाताश्च अम्बरे स्थिताः। राक्षसेन्द्रागिरिनिभाः शरैः शक्तिरुष्टितोमरैः निरुच्छ्वासं हरिं चक्रुः प्राणायामा इव द्विजम्। निशाचरैस्ताड्यमानः मीनैरिव महोदधिः शार्ङ्गम् आयम्य दुर्धर्षः राक्षसेभ्यो सृजच्छरान्। शरैः पूर्णायतोत्सृष्टैः वज्रकल्पैर्मनोजवैः चिच्छेद विष्णुर्निशितैः शतशोथसहस्रशः। विद्राव्य शरवर्षेण वर्षवायुरिवोत्थितम् पाञ्चजन्यं महाशङ्खं प्रदध्मौ पुरुषोत्तमः। सोऽम्बुजो हरिणाध्मातः सर्वप्राणेन शङ्खराट् ररास भीमनिर्हरादः त्रैलोक्यं व्यथयन्निव। शङ्खराजरवहासोऽथ त्रासयामास राक्षसान् मृगराजैवारण्ये समदानिव कुञ्जरान्। न सेकुरश्वाः संस्थातुं विमदाः कुञ्जराभवन् स्यन्दनेभ्यश्च्युता वीराः शङ्खरावितदुर्बलाः। शार्ङ्गचापविनिर्मुक्ताः वज्रतुल्याननाः शराः विदार्यतानि रक्षांसि सुपुङ्खा विविशुः क्षितिम्। भिद्यमानाः शरैः सङ्ख्ये नारायणकरच्युतैः निपेतो राक्षसा भूमौ शैलावज्रहता इव। व्रणानि परगात्रेभ्यः विष्णुचक्रकृतानि वै अश्रुक्षरन्ति धाराभिः स्वर्णधारा इवाचलाः। शङ्खराजरवश्चापि शार्ङ्गचापरवस्तथा राक्षसानां रवांश्चापि ग्रसते वैष्णवो रवः। तेषां शिरोधरान् धूतान् शरध्वजधनूंषि च रथान् पताकास्तूणीरान् चिच्छेदसहरिः शरैः। सूर्यादिवकरा घोराः ऊर्मयः सागरादिव
पर्वतादिव नागेन्द्राः धारौघा इव चाम्बुदात् तथा शार्ङ्गविनिर्मुक्ताः शरानारायणेरिताः निर्धावन्ति शवस्तूर्णं शतशोथसहस्रशः शरभेण यथा सिंहः सिंहेन द्विरदा यथा द्विरदेन यथा व्याघ्राः व्याघ्रेण द्वीपिनो यथा द्वीपिनेव यथा श्वानः शुनामार्जारका यथा मार्जारेण यथा सर्पाः सर्पेण च यथा खवः तथा ते राक्षसाः सर्वे विष्णुना प्रभविष्णुना द्रवन्ति द्राविताश्चान्ये शायिताश्च महीतले राक्षसानां सहस्राणि निहत्य मधुसूदनः वारिजं पूरयामास तोयदं सुरराडिव नारायणशरत्रस्तं शङ्खनादसुविह्वलं ययौ लङ्काम् अभिमुखं प्रभग्नं राक्षसं बलम् प्रभग्ने राक्षसबले नारायणशराहते सुमालीशरवर्षेण निववाररणे हरिम् स तु तं छादयामास निहार इव भास्करम् राक्षसाः सत्त्वसम्पन्नाः पुनर्धैर्यं समाददुः अधसोऽभ्यपतद्रोषात् राक्षसो बलदर्पितः महानादं प्रकुर्वाणः राक्षसान् जीवयन्निव उत्क्षिप्य लम्बाभरणं धुन्वन् करमिव द्विपः ररास राक्षसो हर्षात् स तटितो यदो यथा मालेर्नर्दतस्तस्य शिरोज्ज्वलितकुण्डलं चिच्छेदयन्तु रश्वाश्च भ्रान्तास्तस्य तु रक्षसः तैरश्वैर्भ्राम्यते भ्रान्तैः सुमाली राक्षसेश्वरः इन्द्रियाश्वैः परिभ्रान्तैः धृतिहीनो यथा नरः ततो विष्णुं महाबाहुं प्रापतन्तं रणाजिरे हृते सुमालेरश्वैश्च रथे विष्णुरथं प्रति माली चाभ्यद्रवद्युक्तः प्रगृह्य सशरं धनुः मालेर्धनुश्च्युता बाणाः कार्तस्वरविभूषिताः विविशुः हरिमासाद्य क्रौञ्चं पत्ररथा इव अद्यमानः शरैः सोऽथ मालिमुक्तैः सहस्रशः चुक्षुभेन रणे विष्णुः जितेन्द्रियैवाधिभिः अथ मौर्वीस्वनं श्रुत्वा भगवान् भूतभावनः मालिनं प्रति बाणौघान् ससज्जारिनिषूदनः ते मालिदेहम् आसाद्य वज्रविद्युत्प्रभाः शराः पिबन्ति रुधिरं तस्य नागा इव सुधारसम् मालिनं विमुखं कृत्वा शङ्खचक्रगदाधरः मालिमौलिं ध्वजं चापं वाजिनश्चाप्यपातयत् विरधस्तु गदां गृह्य
माली नक्तञ्चरोत्तमः आपुप्लुवे गदापाणिः गिर्यग्रादिव केसरी गदया गरुडेशानम् ईशानमिव चान्तकः ललाटदेशेभ्यः नत् वज्रेणेन्द्रो यथाचलम् गदयाभिहतस्तेन मालिना गरुडो भृशम् रणात् पराङ्मुखं देवं कृतवान् वेदनातुरः पराङ्मुखे कृते देवे मालिना गरुडेन वै उदतिष्ठन् महान् शब्दः रक्षसाम् अभिनर्दताम् रक्षसां रवतां रावं श्रुत्वा हरिहयानुजः तिर्यगास्थाय संक्रुद्धः पक्षीसे भगवान् हरिः पराङ्मुखोऽप्युत्ससज्ज मालेश्चक्रं जिघांसया तत्सूर्यमण्डलाभासं स्वभासा भासयन्नभः कालचक्रनिभं चक्रं मालेः शीर्षमपातयत् तच्छिरो राक्षसेन्द्रस्य चक्रकृतं विभीषणं पपातरुधिरोद्गारि पुरा राहुशिरो यथा ततः सुरैः सुसंहृष्टैः सर्वप्राणसमीरितः सिंहनादरवोन्मुक्तः साधु देवेति वादिभिः मालिनं निहतं दृष्ट्वा सुमाली माल्यवानपि सबलौ शोकसन्तप्तौ लङ्कामेव प्रधावितौ गरुडस्तु समाश्वस्तः सन्निवृत्य यथा पुरा राक्षसान् द्रावयामास पक्षवातेन कोपितः चक्रकृतास्य कमलाः गदा सञ्चूर्णितो रसः लाङ्गलग्लपितग्रीवाः मुसलैर्भिन्नमस्तकाः केचिच्चैवासिना छिन्नाः तथान्ये शरपीडिताः निपेतुरम्बरात् तूर्णं राक्षसाः सागराम्भसि नारायणो बाणवराशनीभिः विदारयामास धनुः प्रमुक्तैः नक्तञ्चरान् मुक्तविधूतकेशान् यथा शनीभिः सतटिन्महाभ्राः भिन्नातपत्रं पतमानमस्त्रं शरैरपध्वस्तविनीतवेषं विनिःश्रुतान्त्रं भयलोलनेत्रं बलं तदुन्मत्ततरं बभूव सिंहार्दितानामिव कुञ्जराणां निशाचराणां सह कुञ्जराणां रवाश्च वेगाश्च समं बभूवुः पुराणसिंहेन विमर्दितानाम् ते वार्यमाणा हरिबाणजालैः स्वबाणजालानि समुत्सृजन्तः धावन्ति नक्तञ्चरकालमेघाः वायुप्रभिन्ना इव कालमेघाः चक्रप्रहारैर्विनिकृतशीर्षाः सञ्चूर्णिताङ्गाश्च गदाप्रहारैः असिप्रहारैर्द्विविधा विभिन्नाः पतन्ति शैला इव राक्षसेन्द्राः
विलम्बमानैर्मणिहारकुण्डलैः निशाचरैर्नीलबलाहकोपमैः निपात्यमानैर्ददृशे निरन्तरं निपात्यमानैरिव नीलपर्वतैः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे